नमस्ते एकनवतितमं दशकं भक्तेरेव निःश्रेयस हेतुत्व वर्णनं भक्ति इज द बेस्ट मार्ग टू अटेन मोक्ष दैट इज द एक्सप्लेनेशन गिवन इन दशकं 91 श्रीकृष्ण त्वत्पदोपासनं अभयतमं भद्दमित्यार्थ दृष्टेः मत्स्य मर्त्यस्य आर्तस्य मत्स्यार्थस्य मन्ये व्यपसरति भयं येन सर्वात्मनैव यत्तावत् त्वत्प्रणीतान् इह भजन विधीन् आस्थितो मोहमार्गे धावन् अप्यावृताक्षः स्खलति न कुहचित् देवदेवाखिलात्मन् भूमन् कायेन वाचा मुहुरपि मनसा त्वद्बल प्रेरितात्मा यद्यत् कुर्वे समस्तं तदिह परतरे त्वय्यसावर्पयामि जात्यापीह श्वपाकस्त्वयि निहितमनः कर्म वागीन्द्रियार्थ प्राणो विश्वं पुनीते न तु विमुखमनास्त्वत्पदात् विप्रवर्यः भीतिर्नाम द्वितीयाद् भवति ननु मनःकल्पितं च द्वितीयं नै तेनैक्याभ्यासशीलो हृदयमिह यथाशक्ति बुद्ध्या निरुन्ध्यां मायाविद्धेत् तु तस्मिन् पुनरपि न तथा भाति मायाधिनाथं तत्त्वां भक्त्या महत्या सततम् अनुभजन् ईशन् ईश भीतिं विजह्यां भक्तेरुत्पत्ति वृद्धि तव चरणजुषां संगमेनैव पुंसाम् आसाद्ये पुण्यभाजां श्रिय इव जगति श्रीमतां संगमेन तत्संगो देव भूयान् मम खलु सततं तन्मुखाद्दुन्मिषद्भिः त्वन्माहात्म्यप्राकारैर्भवति च सुदृढा भक्तिरुद्धूतपापा श्रेयो मार्गेषु भक्तावधिकं बहुमतिर्जन्मकर्माणि भूयो गायन् क्षेमाणि नामान्यपि तदुभयतः प्रद्रुतं प्रद्रुतात्मा उद्यत्हासः कदाचित् कुहचिदपि रुदन् क्वापि गर्जयन् प्रागयन् उन्मादीव प्रनृत्यनपि कुरु करुणां लोकबाह्यश्चरेयं भूतान्येतानि भूतात्मकमपि सकलं पक्षी मत्स्यान् मृगादीन् मर्त्यान् मित्राणि शत्रूनपि यमितमतिस्त्वन्मयान् मयान्यान यानमानि त्वन्मयान्यानमानि त्वत्सेवायां हि सिद्ध्येन्मम तव कृपया भक्ति दार्ढ्यं विरागः त्वत्तत्त्वस्य अवबोधोऽपि च भुवनपते यत्नभेदं निभिनैव नो मुह्यन् क्षुत्रडाध्यैर्भवसरणि भवैस्त्वन्निलीनाशयात्वात् चिन्ता सातत्यशाली निमिष लवमपि त्वत्पदात् अप्रकम्पः इष्टानिष्टेषु तुष्टिव्यसनविरहितो मायिकत्व अवबोधात् ज्योत्स्नाभिः त्वन्नखेन्दोः अधिकशिशिरतनो अशिशिरतेन आत्मना सञ्चरेयम् भूतेष्वेषु त्वदैक्यस्मृति समधिगतौ नाधिकारो अधुना चेत्त्वत्प्रेम त्वत्कमैत्री जडमतिषु कृपा
द्वित्सु भूयादुपेक्षा अर्चायां वा समर्चा कुतुकं उरुतर श्रद्धया वर्धतां मे त्वत्संसेवी तथापि द्रुप्तम उपलभते भक्तलोकोत्तमत्वम् आवृत्य त्वत्स्वरूपं क्षिति जल मरुदाध्यात्मना विक्षिपन्ति जीवान् भूयिष्ठ कर्मावली विवशगतीन् दुःखजाले क्षिपन्ति त्वन्माया माभिभून् मामयि भुवनपते कल्पते तत्प्रशान्त्यै त्वत्पादे भक्तिरेव अवददयि विभो सिद्धयोगी प्रबुद्धः दुःखानालोक्य जन्तुषु अलम् उदितविवेको अहमाचार्यवर्यात् लब्ध्वा त्वद्रूपतत्त्वं गुणचरितकथाद् उद्युद्भवद्भक्तिभूमा मायामेनां तरित्वा परमं सुखमये त्वत्पदे मुदिताहे तस्यायं पूर्वरङ्गः पवनपुरपते नाशयेशेष रोगान् इति श्रीमन्नारायणीये भक्तिरेव निःश्रेयस हेतुत्ववर्णनं नाम एकनवतितमं दशकम् द्विनवतितमं दशकं दट् इस् 92nd दशकं कर्ममिश्रभक्तिस्वरूपवर्णनं वेदैः सर्वाणि कर्माणि अफलपरतया वर्णितानीति बुद्ध्वा तानि त्वय्यर्पितान्येव हि समनुचरन् यानि नैष्कर्म्यमीश मा भूद्वेदैर्निषिद्धे कुहचिदपि मनःकर्मवाचां प्रवृत्तिर्दुर्वर्जं चेदवाप्तं तदपि खलु भवत्यर्पये चित्प्रकाशे यस्त्वन्यः कर्मयोगस्तव भजनमयस्तत्र चाभीष्टमूर्तिं हृद्यां सत्त्वैकरूपां दृशदि हृदि मृदि क्वापि वा भावयित्वा पुष्पैर्गन्धैर्निवेद्यैरपि च विरचितैर्शक्तितो भक्तिपूतैर्नित्यं वर्यां सपर्यां विदददयि विभो त्वत्प्रसादं भजेयम् स्त्रीशूद्रः त्वत्कथाधिश्रवणविरहिताः आसतां ते दयार्हाः त्वत्पादासन्नयातान् द्विजकुलजनुषो हन्त शोषाम्यशान्तान् वृत्त्यर्थं ते यजन्तो बहुकथितमपि त्वन्मना कर्णयन्तो दृप्ता विद्याभिजात्यैः किमु न विदधते तादृशं मा कृता मां पापोऽयं कृष्ण रामेति अभिलपति निजं गूहितुं दुश्चरित्रं निर्लज्जयास् लज्जस्यास्य वाचा बहुतर कथनीयानि मे विघ्नितानि भ्राता मे वन्ध्यशीलो भजति किल सदा विष्णुमित्थं बुधांस्ते निन्दन्ति उच्चैरसन्ति त्वयि निहितमतीं तादृशं मा कृथा मां श्वेतश्चायं कृते त्वां मुनिवरवपुषं प्रीणयन्ते तपोभिः त्रेतायां श्रुवाद्यङ्कितम् अरुणतनुं यज्ञरूपं यजन्ते सेवन्ते तन्त्रमार्गैः विलसत् अरिगदं द्वापरे श्यामलाङ्गं नीलं सङ्कीर्तनाद्यैरिह कलिसमये मानुषास्त्वां भजन्ते सोऽयं कालेयकालो जयति मुररिपो यत्र यत्र सङ्कीर्तनाद्यैर्नियत्नैर्नियत्नैरेव
मार्गैर अखिलद नचिरात त्वत्प्रसादं भजन्ते जाता श्रेता स्तेता कृतादावपि हि किल कलौ संभवं कामयन्ते देवात् दैवात् तत्रैव जातान् विषय विषरसैर् मा विभो वञ्चयास्मान् भक्तास्तावत् कलौ स्युः द्रमिलभुवि ततो भूरिश तत्र चोच्चैः कावेरीं ताम्रपर्णीम् अनुकिल कृतमालां च पुण्यां प्रतीचीं हा मां ये तत् अन्तर्भवमपि च विभो किञ्चित् अञ्चत्रसं त्वत्या त्वय्या शापाशैः निर्बध्य भ्रमय न भगवन् पूरयन् त्वन्निषेवाम् दृष्ट्वा धर्मद्रुहं तं कलिम् अपकरुणं प्राङ् महीक्षित् परीक्षित् हन्तुं व्याकृष्ट खङ्गोऽपि न विनिहतवान् सारवेदी गुणांशात् त्वत्सेवाद्यासु सेवाद्यासु सिद्ध्येत् असह्य असहिदः सिद्ध्येत् असत् इह न तथा त्वत्परे चैष भीरु यत्तु प्रागेव रोगादिभिः अपहरते तत्र शिक्षयैनं गंगा गीता च गायत्र्यपि च तुलसिका गोपिका चन्दनं यत् सालग्रामाभिपूजि पूजा परपूरुष तथैकादशी नामावर्णाः एतान् अष्ट्यापि अष्टाप्य अयत्नान्यपि कलिसमये त्वत्प्रसादप्रवृद्ध्या क्षिप्रं मुक्तिप्रदानीति अभिदधुर् ऋषयस्तेषु मां सज्जयेताः देवर्षीणां पितॄणामपि च पुनर्न पुनर्ऋणी किङ्करो वा स भूमन् यो असौ सर्वात्मना त्वां शरणमुपगतः सर्वकृत्यानि हित्वा तस्योत्पन्नं विकर्माणि अखिलम् अपनुदस्यैव चित्तस्थितस्त्वं तन्मे पापोत्थतापान् पवनपुरपते रुन्धि भक्तिं प्रणीयाः इति श्रीमन्नारायणीये कर्ममिश्रभक्तिस्वरूपवर्णनं नाम द्विनवतितमं दशकं समाप्तम्। नमस्ते।